श्री देव्या ओम नमः श्री देव्या ओम नमः श्री देव्या श्री वीतरागाय नमः। ओम नमस्ते भगवते श्रीमते वासुदेवाय द्वादश गण परमिष्ठिताय शुक्ल ध्यानाय पवित्र सर्वज्ञ स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमय व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोक वंशकराय सत्य ज्ञानाय सत्य ब्राह्मणे धारण फणा मंडल मंडिताय ऋषि आरिका शावक शाविका प्रमुख शतसंग उपसर्ग विनाशनाय घाती कर्म नाशनाय अघाती कर्म नाशनाय अपादम अस्माकं श्रेष्ठ श्रीमान गौरव जी रजनी जी नीरू जी सा परिवार से श्रेष्ठ श्रीमान मणिकांत जी पूजा जी के समस्त लाभ हेतु एवं आरोग्यार्थम च श्रेष्ठ श्रीमान अभिषेक जी रविकांत जी ममता जी सविता जी एवं समस्त संस्थानों मैदानों संयुक्त परिवार से एवं समस्त ज्ञान गुरुकुल के छात्र छात्रा सा परिवार से एवं समस्त संतान मरीज के शीघ्र स्वास्थ्य लाभ हेतु एवं समस्त देखने वाले सुनने वाले सा परिवार से व्याधि धनंतु व्याधि धनंतु व्याधि धनंतु मृत्यु रति कामम बलि कामम पापम भैरम शल्यम सर्वनिघ्नं सर्वायुघ्नं सर्वरोगं सर्वसर्गं सर्वविघ्नं सर्वराज्यं सर्वचोर्भयं सर्वदुष्टभयं सर्वमृगभयं सर्वदुष्टभयं सर्वरोगमन्तं सर्वसंयोगं सर्वक्षयरोगं सर्वरोगमुक्तभोगं सर्वकुलभोगं सर्वनरमार्यं सर्वजमार्यं सर्वश्मार्यं सर्वहिष्मार्यं सर्वमार्यं सर्धान्यमार्यं सर्वृक्षमार्यं सर्वलतामार्यं सर्वरत्नमार्यं सर्वपुष्पमार्यं सर्वफलमार्यं सर्वराष्ट्रमार्यं सर्वेशमार्यं सर्वविश्वमार्यं सर्वभूताल शापिनी डाकिनी ज्ञानी सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकम्। ओम शुभ शर्मा महाराज मम चक्र विक्रम सत्य तेजो शौर्य शांति कुरु सर्व जीवन नंदनम सर्व जनानंदनम सर्व भव्यानंदनम सर्व गोकुलानंदनम सर्व राम नगर खेत करवट मटक पत्ता दोनमुख संभानंदनम सर्व योगानंदनम सर्व ईशानंदनम सर्व यजमानंदनम सर्व हन हन दह दह पच पच कुट कुट शीघ्रम शीघ्रम यत शोभितर लोकेशु व्याधिवेशन वैजताम अभितक्षमारोग्यं स्वस्तिरस्तु विदेति श्री शांतिरस्तु। गुप्त धन धान सदासु चंद्रपुर वासपुर मल्लिवनाथ वर्धमान पुष्पदत्त रायनाथ शीतलनाथ नेमिनाथ इत्यादिभ्यो नमः। यत्र शांति गंधोदग्धानाभूषणं श्री शांतिरस्तु शुभमस्तु कल्याणमस्तु नित्यमारोग्यमस्तु सर्वपुष्टिरस्तु।